ऋतमानभायमुच्यतः तदाह हरिद्रेण अधिवासं कारयेत्। ॐ कस्य कस्य त्रियायुषं जमदग्ने त्रियायुषं यद्धेवाना त्रियायुषं लगे दियो। ॐ कस्य कस्य त्रियायुषं जमदग्ने त्रियायुषं यद्धेवाना त्रियायुषं तनमयस्तु त्रियायुषम्। ॐ कस्य कस्य त्रियायुषं जमदग्ने त्रियायुषं यद्धेवाना त्रियायुषं तनमयस्तु त्रियायुषम्। ॐ अनेन मन्त्रेण भगवति मा मौलादिभ्यै नमः, मौलादिभ्यै नमः। हरिद्रेण अधिवासं कारयेत्। ॐ कश्यपस्य त्रियायुषं जमदग्ने त्रियायुषं यद्धेवाना त्रियायुषं तन्मस्तु त्रियायुषम्। अंशुना ते अंशुः पुच्यतां परसा परः गन्धस्ते सोममतो मदाय रस अच्युताः। तदनन्तरं सिन्दूराधिवासाः। ॐ भ्रूणिवक सिन्दूरे भक्तार्धनेषु धनासु वाक्प्रमयाः कथयन्ति योः ऋतस्य धारा हर्षोमवाजि आस्तान्नुभन्दिमभिर्नमानाः। ॐ सिन्दूरेव प्रार्थनेषु घनासो वातप्रमयाः पतयन्ति योः घृतस्य धारा अरसोमवादि। आस्तान्नुभन्दिमभिर्नमानाः।